दुर्गा दुर्गतीशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतीशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतीशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतीशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतीशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः
दुर्गभामः दुर्गभः दुर्गदारिणी। ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्तिनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी। ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्तिनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी। ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्तिनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी। ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्तिनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी। ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्तिनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी
दुर्गमाङ्गी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदायिनी ॐ दुर्गा दुर्गतीशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गमज्ञानसंस्थानः दुर्गमध्यानभासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थस्वरूपिणी दुर्गमासुरसहन्त्री दुर्गमायुधधारिणी दुर्गमाङ्गी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदायिनी ॐ दुर्गा दुर्गतीशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गमज्ञानसंस्थानः दुर्गमध्यानभासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थस्वरूपिणी दुर्गमासुरसहन्त्री दुर्गमायुधधारिणी दुर्गमाङ्गी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदायिनी ॐ दुर्गा दुर्गतीशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गमज्ञानसंस्थानः दुर्गमध्यानभासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थस्वरूपिणी दुर्गमासुरसहन्त्री दुर्गमायुधधारिणी दुर्गमाङ्गी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदायिनी ॐ दुर्गा दुर्गतीशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गमज्ञानसंस्थानः दुर्गमध्यानभासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थस्वरूपिणी दुर्गमासुरसहन्त्री दुर्गमायुधधारिणी दुर्गमाङ्गी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदायिनी ॐ दुर्गा दुर्गतीशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गमज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गमज्ञानसंस्थानः दुर्गमध्यानभासिनिः दुर्गमोह दुर्गमगः
दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः
दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनीः दुर्गमोह दुर्गमगः दुर्गमाते स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गाः दुर्गति शमनी दुर्गा पत्ति निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनीः दुर्गमोह दुर्गमगः दुर्गमाते स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गाः दुर्गति शमनी दुर्गा पत्ति निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनीः दुर्गमोह दुर्गमगः दुर्गमाते स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गाः दुर्गति शमनी दुर्गा पत्ति निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनीः दुर्गमोह दुर्गमगः दुर्गमाते स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गाः दुर्गति शमनी दुर्गा पत्ति निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनीः दुर्गमोह दुर्गमगः दुर्गमाते स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गाः दुर्गति शमनी दुर्गा पत्ति निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः
दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गं विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ओम दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा
दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गा दुर्गतिशमनी दुर्गा पत्नी निवारिणी
दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गः दुर्गतिशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गः दुर्गतिशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गः दुर्गतिशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ दुर्गः दुर्गतिशमनी दुर्गा पत्नीनिवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मा स्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गभः दुर्गदारिणी ॐ
दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी ॐ दुर्गा दुर्गति शमनी दुर्गा पत्नी निवारिणी दुर्गमक्षगणी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्विनिहन्त्री दुर्गमापहा दुर्गम ज्ञानिदः दुर्गदैत्यलोक दवानलः दुर्गमः दुर्गमालोकः दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदः दुर्गम विद्यः दुर्गमाश्रितः दुर्गम ज्ञान संस्थानः दुर्गम ध्यान भासिनिः दुर्गमोह दुर्गमगः दुर्गमार्थ स्वरूपिणी दुर्गमासुर सहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमतः दुर्गम्यः दुर्गमेश्वरी दुर्गभीमाः दुर्गभामः दुर्गवः दुर्गदारिणी